शुद्धा निष्कामधर्मै प्रवरगुरुगिरा तत्स्वरूपं परं ते। शुद्धं देहेन्द्रियादि व्यपगतमखिल व्याप्तम् आवेदयन्ते। नानात्वस्थौल्यकार्श्यादि तु गुणज वपुः सङ्गतोऽध्यासितं ते। वन्ये दारुप्रभेदेष्विव महदनुता दीप्तता शान्ततादि। आचार्याख्याधरस्तारणि समनुमिलत् शिष्यरूपोत्तरारण्या वेदोद्भासितेन स्फुटतर परिबोधाग्निना दह्यमाने। कर्माळी वासना तत्कृततनु भुवनभ्रान्तिकान्तारपूरे दाह्याभावेन विद्याशिखिनि च विरते त्वन्मयी खल्ववस्था। एवं त्वत्प्राप्तितोऽन्यो न हि खलु निखिलक्लेशहानेरुपायो नैगान्धात्यन्तिकास्ते कृषिवदगदषाड्गुण्यषट्कर्मयोगाः। दुर्वैकल्यैरकल्या अपि निगमपथ तत्फलान्यप्यवाप्ता मत्तास्त्वां विस्मरन्तः प्रसजति पतने यात्यनन्दान् विषादान्। त्वल्लोकादन्यलोकः क्वनु भयरहितो यत्परार्धद्वयान्ते त्वद्भीतः सत्यलोकेऽपि न सुखवसति पद्मभूपद्मनाभ। एवं भावे त्वधर्मार्जित बहुतमसां का कथा नारकाणां तन्मे त्वं चिन्धिबन्धं वरद कृपणबन्धो कृपापूरसिन्धो। याथार्थ्यात् त्वत्मयस्यैव हि मम न विभो वस्तुतो बन्धमोक्षौ माया विद्यातनुभ्यां तव तु विरचितौ स्वप्नबोधोपमौ तौ। बद्धे जीवद्विमुक्तिं गतवति च भिदा तावती तावदेको भुङ्क्ते देहद्रुमस्तो विषयफलरसान्नापरो निर्व्यथात्मा। जीवन्मुक्तत्वमेवं विधमिति वचसा किं फलं दूरदूरे तन्नामा शुद्धबुद्धे न च लघुमनसः शोधनं भक्तितोऽन्यत् तन्मे विष्णो कृषीठाः त्वयि कृतसकलप्रार्पणं भक्तिभारं येन स्यामंशु किञ्चित् गुरुवचनमिलत् त्वत्प्रबोधस्त्वदात्मा। शब्दब्रह्मण्यपीह प्रयतितमनस त्वां न जानन्ति केचित् कष्टं वन्द्याश्रमास्ते चिरतरम् इह तां बिभ्रते निष्प्रसूतिं। यस्यां विश्वाभिराम सकलमलहर दिव्यलीलावतार सच्चित्सान्द्रं च रूपं तव न निगदितं तां न वाचं भ्रियासम्। यो यावान् यादृशो वा त्वाम् इति किमपि नैवावगच्छामि भूमन् न एवं चानन्यभावः त्वदनुभजनम् एवाद्रिये चैद्यवैरिन्। त्वल्लिङ्गानां त्वदङ्घ्रि प्रियजनसदसां दर्शनस्पर्शनादि भूयान्मे त्वत्प्रभूजानतिनुति गुणकर्मानुकीर्त्यादरोऽपि। यद्यल्लभ्येत तत्तत्तव समुपहृतं देवदासोऽस्मि तेऽहं। त्वद्गेहोन्मार्जनाद्यं भवतु मम मुहुः कर्म निर्मायम् एव। सूर्याग्निब्राह्मणात्मादिषु लसित चतुर्बाहुम् आराधये त्वां त्वत्प्रेमार्द्रत्वरूपो मम सततमभिष्यन्ददां भक्तियोगः। ऐक्यं ते दानहोमव्रतनियमतप साङ्ख्ययोगैर्दुरापं त्वत्सङ्गेनैव गोप्यः किल सुकृतितमा प्रापुरानन्दसान्द्रम्। भक्तेष्वन्येषु भूय स्वपि बहुमनुषे भक्तिमेव त्वमासां तन्मे त्वद्भक्तिमेव द्रढय हरगदान् कृष्ण वातालयेश। श्री गुरुवायूरप्पा शरणम्।